संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। शुभ सायं। नमस्कारः महोदय। नमस्कारः महोदय। अस्तु अस्तु आरम्भं कुर्मः पाठस्य। अपादानकारकं कारकविषये पाठः प्रचलति अस्माकं। तत्र तृतीय करणकारकं वयं पठितवन्तः। क्रियायाः यत् साधनं नाम कर्ता यत् कार्यं कर्तुम् इच्छति तत्र कार्यस्य साधनं यदस्ति उपकरणं तस्य करणम् इति करणकारकं भवति। तत्र तृतीया विभक्तिः भवति इति सूत्रद्वयं। दानस्य उद्देशः नाम अहं यत् कार्यं कुर्वन् अस्मि तत् कर्म अस्य निमित्तं भवतु इति उद्दिष्टं यदस्ति तस्य सम्प्रदानम् इति नाम तस्य चतुर्थी विभक्तिः। एतद्वयं वयं पठितवन्तः। अग्रे अस्ति तृतीयं कारकम् अपादानकारकम् इति पठनीयमस्ति। एतानि वाक्यानि परिशीलयत। फलं वृक्षात् पतति, सचिवः विदेशात् आगच्छति, विनायकः विद्यालयात् गृहं याति। एतानि त्रीणि वाक्यानि। प्रथमवाक्ये क्रिया अस्ति पतति, द्वितीयवाक्ये आगच्छति, तृतीयवाक्ये याति इति त्रीणि क्रियापदानि सन्ति। कर्तृपदमस्ति फलं, सचिवः, विनायकः इति त्रीणि कर्तृपदानि। पतनम् इत्यस्य अर्थः अस्ति एकस्मिन् स्थाने उपरिष्टात् अधः अधोदेशप्राप्तिः इति क्रिया। उपरि कुत्रापि स्थापितमस्ति, हस्ते वा वृक्षस्य उपरि वा शिरसि वा कुत्रापि स्थापितं तत् अधोदेशं गच्छति इति क्रिया। आगच्छति इति क्रियायाम् एकत्र विद्यमानं वस्तु अन्यत् स्थानं गच्छति। तद् रैल्यानं वा मनुष्यः वा गमनक्रियायाः भावः सः। तद् गमनं वा भवतु आगमनं वा भवतु, कर्ता एकस्मात् स्थानात् द्वितीयं स्थानं प्राप्नोति। याति इत्युक्ते तीस्कुवेल्लडम् अथवा वेल्लटम् इति वाक्क्रियायां तत्रापि सः एव भावः अस्ति, एकस्मात् स्थानात् द्वितीयं स्थानं प्राप्नोति। त्रिषु क्रियापदेषु अपि अंशद्वयं कामन् अस्ति। एकवारं कृपया अनुष फोन् చేస్తోంది। हरि ओं, श्रूयते खलु? आं महोदय। इदानीं पतति, आगच्छति, याति इति त्रिषु क्रियापदेषु अपि कर्ता यः कोऽपि भवतु, क्रियायाः स्वरूपमस्ति कर्ता एकं स्थानं त्यक्त्वा द्वितीयस्थानं प्राप्नोति इति तात्पर्यं। पतने, आगमने, याति इति, स्वीकरोति तादृशक्रियासु एकत्र विद्यमानं वस्तु अन्यत् स्थानं नाम एकं स्थानं त्यजति, द्वितीयं स्थानं प्राप्नोति इति व्यवस्था। तत्र यत् स्थानं त्यक्त्वा द्वितीयस्थानं गच्छति तस्य नाम भवति अवधिभूतः इति वयं वदामः। तस्य पञ्चमी विभक्तिः इति। इदानीं किञ्चित् जागरूकतया अंशद्वयम् अत्र स्मर्तव्यमस्ति। पतति, गच्छति, स्वीकरोति, याति इत्यत्र एकं स्थानं त्यक्त्वा द्वितीयं स्थानं प्राप्नोति इति। तत्र स्थानत्यागः स्थानप्राप्तिः इति क्रिया भवति इति एकः पक्षः। द्वितीयः पक्षः, एकस्थानत्यागो वियोगः भवति। वियोगः अंशद्वयस्य भवति। यथा फलस्य वृक्षस्य पूर्वं संयोगः आसीत्, कलिसि उण्डेवि, द्वयोः मध्ये वियोगः, पतनेन किम् अभवत्, व्यवधानं, ग्याप् आगतमस्ति। तत्र फलं चलति
नाम एकं स्थानं त्यजति द्वितीयं स्थानं गच्छति। वृक्षः स्थिरः अस्ति, कुत्र पतनक्रियायां वृक्षः स्थिरः, वृक्षे कम्पनमस्ति किन्तु पतनक्रियायां स्थिरम् एकं भवति, चलितम् एकं भवति। चलनं कुत्र अस्ति इत्युक्ते फले अस्ति, स्थिरं किं वृक्षः। सचिवः विदेशात् आगच्छति, आगमने अपि वियोगः अस्ति, वियोगे किं स्थिरमस्ति किं चलति? विदेशात् स्थिरं, विदेशः स्थिरः अस्ति, न चलति कुत्रापि। सचिवः तत् त्यक्त्वा आगच्छति। विनायकः विद्यालयात् गृहं याति इत्यत्र विद्यालयं त्यक्त्वा गृहं गच्छति। त्यागे अंशद्वयस्य वियोगः अस्ति, विनायकस्य विद्यालयस्य च वियोगः अस्ति। विनायकविद्यालययोः स्थिरं किं किं चलति? विद्यालयं स्थिरं विनायकः चलति। एवं वियोगः यदा भवति एकः स्थिरः भवति एकः चलति। तत्र स्थिरः यः अस्ति तस्य नाम भवति अवधिभूतम्। यत् स्थिरं तस्य नाम भवति अवधिभूतम्। अवधिभूतम् इत्युक्ते वियोगक्रियायां यत् स्थिरं कुत्रापि न गच्छति, यत् चलति तद् कर्तृपदं भवति इति तात्पर्यं। तद् अग्रे अधः पश्यामः। एतेषु प्रथमवाक्ये फलस्य वृक्षेण वियोगः जातः। फलः वृक्षं त्यजति, अन्यत् स्थानं गच्छति। फलं चलति, वृक्षः स्थिरः अस्ति। वृक्षः वियोगस्य अवधिभूतः स्थिरः इत्यर्थः। द्वितीयवाक्ये सचिवस्य विदेशेन च वियोगः जातः। तत्र सचिवः चलति, वियोगः अस्ति विदेशे अपि, किन्तु विदेशः अवधिभूतः अस्ति। पूर्वं तु संयोगः आसीत्। कुत्र? सचिवः विदेशे आसीत्, विदेशस्य सचिवस्य संयोगः आसीत्। विदेशं त्यक्त्वा सचिवः अत्र आगतवान्, तत्र वियोगः अस्ति। विदेशः वियोगस्य अवधिभूतः अस्ति। तृतीयवाक्ये विनायकस्य विद्यालयेन वियोगः जातः, वियोगस्य अवधिभूतः अस्ति विद्यालयः स्थिरं। तस्य स्थिरस्य स అపాదానం इति नाम అపాదానకారకం। ఎక్కడైనా కూడా కర్త కర్మలకు ఒక స్థానం నుండి ఇంకొక స్థానానికి వియోగం జరిగినప్పుడు స్థిరమైనది అవధిభూతం అని అంటాము, దానికి అపాదాన కారకం అని. కర్త కర్మ అని రెండు అన్నాను ఎందుకనంటే అహం బాలాత్ పుస్తకం స్వీకరోమి इति वाक्ये वियोगः अस्ति पुस्तकस्य बालस्य, न तु अहं स्वीकरोमि। कर्तृपदमस्ति मम, किन्तु तत्र किं भवति? बालात् स्वीकरोमि किं पुस्तकं। संयोगः कस्य आसीत्? कस्य कस्य आसीत्? बालकः पुस्तकं, बालस्य पुस्तकस्य च संयोगः आसीत्। अत्र पुस्तकं कर्मपदम्, अतः कर्तृपदस्य अवधिभूतस्य कर्मपदस्य अवधिभूतस्य च यदा वियोगः भवति क्रियाद्वारा, यस्यां क्रियायां वियोगः भवति तत्र अवधिभूतम् अपादानकारकं भवति। कर्तृपदं कर्तृपदं भवति। कर्तृपदं नाम क्रियायाः आश्रयः। पतनं कस्य अस्ति? फलस्य अस्ति पतनम्। आगमनं कस्य अस्ति? सचिवस्य आगमनमस्ति। गमनं कस्य अस्ति? गृहप्राप्तिः कस्य अस्ति इत्युक्ते विनायकस्य अस्ति। अतः अत्र कर्तृपदस्य उदाहरणानि दत्तानि सन्ति। अतः वृक्षशब्दः वृक्षः विदेशः विद्यालयः च अपादानकारकम् इति उच्यन्ते। अपादाने च पञ्चमी विभक्तिः भवति इति नियमः। अत्र पाणिनीयं सूत्रं पठामः। वियोगे सति यत् अवधिभूतं नाम यत् स्थिरम् अस्ति तत् अपादानकारकं भवति। तत्र सूत्रं पाणिनीयं सूत्रं किमस्ति? ध्रुवम् अपाये अपादानम्। अपायः नाम वियोगः।
आक्सिडेण्ट् इति न स्वीकुर्मः। अपायः नाम द्वयोः वस्तुओः द्वयोः अंशयोः वियोगः। तत्र ध्रुवं स्थिरम् अपादानं भवति इति सूत्रस्य अर्थः। ध्रुवं स्थिरम् अपाये वियोगे सति अपादानसंज्ञं प्राप्नोति, अपादानकारकं भवति। विभाग आश्रयः स्थिरः अपादानसंज्ञः स्यात् इति सूत्रस्य अर्थः। अपादानकारकात् पंचमी विभक्तिः भवति। सूत्रमस्ति अपादाने पंचमी। एवं पूर्वतनवाक्येषु वृक्षात् विदेशात् विद्यालयात् इत्यत्र पंचमी विभक्तिः अस्ति। अत्र कोऽपि प्रश्नः अस्ति कस्यापि? एतानि वाक्यानि पठता यथोदाहरणं कोष्टकं पूरयत। बाला कूपात् जलं स्वीकरोति। अत्र जलं कूपे आसीत्, वियोगः जलस्य कूपस्य च अभवत्। तत्र जलम् अधः आसीत्, उपरि आनीतमस्ति। कूपः इत्युक्ते बावि तेलुगुभाषायां, वेल् इति आङ्ग्लभाषायां। तर्हि जलस्य कूपस्य च वियोगः, अत्र जलं कर्मपदं किन्तु स्थिरमस्ति कूपः, तस्मात् कूपात् अपादानकारकम्, अपादाने पंचमी विभक्तिः इति च नियमः। सुधाकरः वृक्षात् फलं चिनोति। తుంచుతాడు లేదు సేకరిస్తాడు, అర్థద్వయమసి చినోతి इति धातोः। सुधाकरः वृक्षात् फलं चिनोति। अत्र वियोगः अस्ति वृक्षस्य फलस्य। वृक्षः स्थिरः, फलं चलति, अतः अत्र वृक्षात् फलं चिनोति इति वाक्यम्। एवं वित्तकोशात् धनम् आनयति, आनयन क्रिया। धनं पूर्वं वित्तकोशे आसीत्, तस्मात् वित्तकोशात् किं जातं? धनम् आनीतमस्ति। धनस्य वित्तकोशस्य च वियोगः अभवत्। तत्र धनं चलति, वित्तकोशः तत्रैव तिष्ठति, अतः वित्तकोशात् इत्यत्र वियोगस्य स्थिरम् अवधिभूतं वित्तकोशः, तत्र पंचमी विभक्तिः। एवं सर्वत्र चिन्तनीयम्। अवतरति मेट्लु दिगडं, वाहनानि दिगडं, वाहने उपविष्टवान् आसीत्, तस्मात् अधः अवतरति। वाहनस्य अधिकारिणः च वियोगः अत्र जातः अस्ति। एवं व्यवस्था। अग्रेपि अस्माभिः तथैव चिन्ता करणीया अस्ति। इदानीं क्रिया अस्ति स्वीकरणक्रिया, पतनक्रिया, आनयनक्रिया, अवतरणक्रिया, पतनक्रिया, आगमनक्रिया, अपहरणक्रिया। एवं षट् क्रियाः सन्ति। कयोः विभागः जातः? कर्तृपदस्य अपादानस्य, कर्मपदस्य वा अपादानस्य वा भवति, तत् अत्र लिखामः। प्रथमम् अस्ति कूपस्य जलस्य, द्वितीये वित्तकोशस्य धनस्य, अधिकारिणः वाहनस्य, लतानां पुष्पाणां च, अग्रजस्य कार्यालयस्य, वित्तकोशस्य धनस्य च वियोगः। तर्हि अपादानविभक्कारकं कस्य अस्ति इति लेखनीयम्। अत्र एतम् अभ्यासं वयं कर्तुं शक्नुमः इति अहं चिन्तयामि। अतः एतदहं न पाठयामि अधिकम्। अग्रिमः विषयः, मुख्यः विषयः किञ्चित् पठनीयः, तत् पाठयामि। अत्र कस्यापि सन्देहः अस्ति वा पंचम अपादानकारके? महोदय चिनोति इति चयनक्रिया वा महोदय? चयनं। धन्यवादः। పూలను తుంపడము అని కూడా అర్థం ఉంది అక్కడ. పూలను తుంచి, పళ్ళను తుంచి సేకరించడము ఇది అర్థద్వయమపి अस्ति తత్ర. మहोदय ధ్రువం ఇత్యత్ర భవాన్ ఉక్తం స్థిరంగా ఉండేది, తదనంతరం అవధిభూతాः इति खलु महोदय? అవధిభూతం నపుంసకలింగే वा पुंलिङ्गे वा चिन्ता नास्ति। धन्यवादः। तत्र अस्ति एव, पाठे अस्ति। स्थिरं नास्ति वा? ध्रुवम् इति अस्ति खलु, ध्रुवशब्दस्य एव स्थिरम् इति अर्थः। अधिकरणकारकं पठामः। अत्र कतिचन विशेषाः सन्ति। एतानि वाक्यानि परिशीलयत। मुरलीकृष्णः आसन्दे उपविशति। उपवेशनक्रिया चलति। तत्र मुरलीकृष्णः उपवेशनक्रियां करोति, अतः यः क्रियां करोति सः कर्ता, तस्य आधारः अस्ति आसन्दः।
नाम उपवेशनं कुत्र भवति इत्युक्ते आसन्दे भवति। హలో హలో కృష్ణ, అమ్మకు ఫోన్ చేయాలి కదా, నేను క్లాస్లో ఉంటానని చెప్పానా? హరి ఓం. ద్వితీయం వాక్యం పశ్యంతు. మాలిని నగరే నివసతి इत्यत्र निवासस्य आधारः अस्ति दिल्ली, अतः दिल्ली नगरे निवसति इति सप्तमी विभक्तिः। नरसिंहाचार्यः शारदाविद्यालये पाठयति। आचार्यः पाठयति, कुत्र? विद्यालये पाठयति, पाठनं चलति, पाठनस्य आधारः विद्यालयः अस्ति। एतेषु प्रथमवाक्ये मुरलीकृष्णस्य उपवेशनक्रियायाः आधारः आसन्दः अस्ति। द्वितीयवाक्ये मालिन्याः निवसनक्रियायाः आधारः अस्ति दिल्लीनगरं। तृतीयवाक्ये नरसिंहाचार्यस्य पाठनक्रियायाः आधारः विद्यालयः अस्ति। अतः आसन्दः दिल्ली विद्यालयः च अधिकरणम् इति नाम प्राप्नुवन्ति, अधिकरणकारकं भवन्ति, तत्र सप्तमी विभक्तिः इति व्यवस्था। अत्र किञ्चित् पश्यामः। क्रियायाः आधारः अधिकरणं, क्रिया यस्य उपरि चलति, नाम क्रियायाः स्थानम् आधारः यः अस्ति तस्य अधिकरणं भवति। तत् कदाचित् कर्तुः आधारः भवति, कर्तृरूपेण आधारः भवति, कदाचित् कर्मणः अपि आधारः भवति। यथा पश्यामः, स च आधारः पूर्वतनत्रिषु अपि अस्ति। कर्तृद्वारा अस्ति अत्र, नाम उपवेशनं कस्य अस्ति? मुरलीकृष्णस्य अस्ति। मुरलीकृष्णः कुत्र अस्ति? आसन्दे अस्ति। निवासः देहलीनगरे भवति, स च निवासः कस्य? मालिनी। इत्युक्ते मालिनी कुत्र अस्ति? दिल्ल्याम् अस्ति। नरसिंहाचार्यः पाठयति, कुत्र पाठनं करोति? विद्यालये। क्वचित् एवमपि भवति, अहं पुस्तकम् उत्पीठिकायां स्थापयामि। स्थापनक्रियायाः आधारः कः अस्ति? उत्पीठिकायाम्। उत्पीठिका। वाक्यं सम्यक् वदन्तु, उत्पीठिकायाम् इति कथं भवति सप्तमी? आधारः कः भवति इति प्रश्नः। उत्पीठिका। किञ्चित् वाक्यं सम्यक् कुर्मः। इदानीमपि दोषान् वदामः चेत् कथम्? इदानीं पश्यन्तु, कः स्थापयति? अहं स्थापयामि, किन्तु अहम् उत्पीठिकायां न उपविशामि खलु। मम आधारः अस्ति वा तत्र? आधारः कस्य अस्ति? पुस्तकस्य अस्ति। पुस्तकं किमस्ति? कर्मपुटं। नाम यदि आधारः कर्तुः आधारः तर्हि अधिकरणम्, अथवा कर्मणः आधारः तदपि अधिकरणं भवति इति तात्पर्यं। करणस्य, सम्प्रदानस्य, अपादानस्य च आधारः यः अस्ति तस्य सप्तमी न भवति। कर्तुः आधारः भवेत्, कर्मणः आधारः भवेत्, सा च क्रिया कर्तृद्वारा क्रियायाः आधारः, कर्मद्वारा क्रियायाः आधारः सप्तमी भवति। तदेव लिखितमस्ति। पूर्वतनेषु त्रिषु अपि उदाहरणेषु कर्तृद्वारा क्रियायाः आधारः अस्ति। यथा मुरलीकृष्णः उपविशति, कुत्र? आसन्दे। मालिनी निवसति, कुत्र? दिल्लीनगरे। नरसिंहाचार्यः पाठयति, कुत्र? विद्यालये। एवमेव कर्मद्वारा अपि सः आधारः भवितुमर्हति, तत्रापि अधिकरणं, तत्रापि सप्तमी विभक्तिः इति क्रमः। उदाहरणं पश्यतु। गिरिधरः पात्रे ओदनं पचति। गिरिधरः ओदनं पचति, पात्रे ओदनं पचति। पात्रे तु गिरिधरः न उपविशति, पात्रं गिरिधरस्य आधारः नास्ति, अपि च अन्नस्य आधारः, तण्डुलस्य आधारः, ओदनस्य कर्मपदस्य आधारः अस्ति पात्रम्। अत्र ओदनं कर्म, पात्रं पाकक्रियायाम् आधारः अस्ति, किन्तु कर्तृद्वारा नास्ति, कर्मद्वारा, कर्मपदेन आधारः अस्ति, तत्र अधिकरणम् इति नाम। एवं कर्तृद्वारा कस्य मैकस्य
महोदय पुटसङ्ख्या पुटसङ्ख्या वा पुटसङ्ख्या अस्ति 174 आं महोदय धन्यवादः कर्तृद्वारा कर्मद्वारा तन्निष्ठक्रियाया नाम कर्तुः या क्रिया अस्ति कर्मणः या क्रिया अस्ति नाम पाकक्रियायां పచనం ఉడకడం అనేది ఎక్కడ ఉంది అన్నంలో ఉంది సో ఉడకడం అనేటువంటి క్రియ అన్నంలో ఉంది కాబట్టి కర్మ ద్వారా ఆధారం వండుచున్నాడు పాకశాలలో అన్నప్పుడు పాకశాల గిరిధరునికి ఆధారం అవుతుంది గిరిధర పాకశాలాయాం పచతి ఇత్యత్ర గిరిధరస్య ఆధారः अस्ति పాకశాల తస్య वा आधारत्वमस्ति आधारे आधारस्य किं नाम अस्ति अधिकरणसंज्ञा भवति तत्र सूत्रमस्ति आधारः अधिकरणं सूत्रं किम् आधारः अधिकरणम् अधिकरणकारकात् सप्तमी विभक्तिः भवति सप्तम्यधिकरणे च इति सूत्रं सप्तम्यधिकरणे च इति सूत्रं तेन आधारस्य सप्तमी विभक्तिः भवति विशेषांशः अधिकरणकारकं न केवलं कर्तुः न केवलं कर्मणः अथवा अपि च कर्तुः अथवा कर्मणः वा यः आधारः अस्ति तस्य अधिकरणम् इति नाम अधिकरणस्य सप्तमी विभक्तिः इति क्रमः एतावत्पर्यन्तं स्पष्टमस्ति प्रश्नं प्रष्टुं शक्नुवन्ति यदि सन्देहः अस्ति महोदय सूत्रद्वयमपि सप्तमी एव महोदय अधिकरणस्य एव महोदय మళ్ళీ మొదటికి వచ్చేసారు లేదు మहोदय రెండు ఉన్నాయి రెండు కూడా ఈ సప్తమికే రాసుకోవాలని అంతే సూత్రం ఒకటే ఉంటుంది ధన్యవాదాలు ప్రతి కారకానికి రెండు సూత్రాలు వస్తాయి ఒకటి సౌజ్ఞ చెప్పేటువంటి సూత్రము రెండోది విభక్తి చెప్పేటువంటి సూత్రం ధన్యవాదాలు సప్తమ్యధికరణే చ అధికరణం అనేది రెండిటికి వస్తుంది కర్మకి కానీ కర్తకు కానీ ఆధారమైన దానికి అధికరణం అనే పేరు ఒకసారి అధికరణం అనే పేరు వచ్చిన తర్వాత సప్తమి విభక్తి వచ్చేస్తుంది अतः पूर्वतनेषु वाक्येषु यदि पृथक् सूत्रं भवति अत्र एतत् सूत्रम् इति लिखितमपि भवति अहं तत् पाठयामि च इदानीम् अतः पूर्वतनेषु वाक्येषु आसन्दे दिल्लीनगरे शारदाविद्यालये इति सप्तमी विभक्तिः प्रयुक्ता अस्ति अत्र विशेषांशः अस्ति अधिकरणकारकं कर्तुः वा कर्मणः वा आधारः भवति इति सारः अग्रे एतानि वाक्यानि पठत उदाहरणानुसारं रिक्तस्थानानि पूरयत कृषीवलः ग्रामे वसति वाक्यं किं कृषीवलः ग्रामे वसति वासः कस्य अस्ति कृषीवलस्य वासः अस्ति तर्हि कृषीवलस्य आधारः कः अस्ति ग्रामः अस्ति निवासार्थम् आधारः अस्ति कृषीवलस्य ग्रामः सर्वत्र वाक्ये स्मर्तव्यं निवासार्थम् आधारः इति पठनीयम् अन्यक्रिया न स्वीकरणीया इति स्मर्तव्यं निवासार्थं कृषीवलस्य आश्रयः कः ग्रामः तरणार्थं हंसस्य आश्रयः अस्ति जलं तरणक्रियायां हंसः आकाशेपि डयते किन्तु डयनक्रिया अत्र नास्ति तरणक्रिया अस्ति तरणक्रियायां हंसस्य आधारः अस्ति जलम् अथवा सरोवरः तडागः कूपः नदी किमपि स्वीकर्तुं शक्नुमः तत्र सप्तमी भवति आकाशस्य न भवति यतः आकाशे डयनं भवति तरणं न भवति अतः सर्वदा वाक्ये यत् क्रियापदमस्ति तदाधारेण अधिकरणं वा अपादानं वा सम्प्रदानं वा इति अस्माभिः चिन्ता करणीया अस्ति इदानीं पुनः प्रथमं वाक्यं पश्यन्तु हंसः जले तरति इति वाक्ये तरणक्रियायां हंसस्य आधारः अस्ति जलम् इदानीं हंसः कर्ता अतः कर्तुः आधारः जलम् इति स्मर्तव्यं शिशुः शय्यायां शेते निद्रा शयनक्रियायां शिशोः आधारः अस्ति शय्या अतः तत्र सप्तमी विभक्तिः मम पठने इच्छा अस्ति इच्छायाः आश्रयः अस्ति पठनं
तत्र सप्तमी विभक्ति। इदानीम् अत्र कर्तृपदं किम्? अहं इच्छा क्रियापदं पश्यन्तु। इच्छा इच्छा अस्ति खलु? किमस्ति? अहमस्मि वा? न, इच्छा अस्ति। इच्छायाः आश्रयः अस्ति पठनं। मयि अपि अस्ति, तद् भिन्नं, किन्तु अत्र षष्ठीविभक्तिः भवति, सम्बन्धकारकं। तदग्रे पठामः। कर्तृकारके तद् भविष्यति, षष्ठीविभक्तिः कथम् आगच्छति। अत्र का अस्ति? इच्छा। इच्छायाः आधारः कः अस्ति? पठनं। यदि पठनं नास्ति तत्र इच्छा न भवति इत्यर्थः। अग्रे चतुर्थं, सः विद्यालये पाठं पठति। अत्र पठन क्रियायाम् आधारः कः अस्ति? विद्यालयः। विद्यालय। इदानीं विद्यालयः कस्य आधारः? तस्य वा पाठस्य वा? पाठस्य। द्वयोः अपि अस्ति। सोऽपि विद्यालये एव अस्ति खलु? सः कुत्र अस्ति? छात्रः विद्यालये अस्ति। पाठः कुत्र अस्ति? तदपि विद्यालये एव अस्ति। नाम मुख्यतया भौतिकरूपेण पश्यामः चेत् छात्रस्य आधारः अस्ति विद्यालयः। पाठः पुस्तकेपि भवितुम् अर्हति, किन्तु छात्रः विद्यालये एव तिष्ठति पठनसमये। अतः विद्यालयः कर्तुः आधारः, पाठस्यापि आधारः भवितुम् अर्हति। कर्मपदम् अस्ति अतः कर्मणः आधारः इति न चिन्तनीयं। जागरूकतया पश्यन्तु, प्रथमवाक्ये कर्मपदं नास्ति अतः कर्तुः आधारः। चतुर्थवाक्ये कर्मपदम् आगतम् अतः कर्मणः आधारः इति न चिन्तयन्तु, किञ्चित् चिन्तनीयं। सः शरावे जलं क्वथयति। शरावः नाम पात्रम्, एकविधं पात्रं। किं कुर्वन्नस्ति? जलं क्वथयति, मरिगिस्तुन्नाडु। क्वथनं नाम मरगपेट्टडम्। इदानीं क्वथनक्रियायाः आधारः अस्ति शरावः, पात्रम्। इदानीं शरावः कस्य आधारः अस्ति? जलस्य आधारः अस्ति। सः तु स्वयं पात्रे न उपविशति खलु, सः तु बहिः तिष्ठति, महानसे तिष्ठति, पाकशालायां तिष्ठति, किन्तु जलं शरावे तिष्ठति। अतः जलस्य आधारः अस्ति शरावः। एवं विठ्ठलः अमेरिकायां सेवां करोति। अत्र करणक्रियायाम् आधारः अस्ति अमेरिका, कार्यं करोति। कुत्र? अमेरिकायाम्। इदानीम् अमेरिका कस्य आधारः अस्ति? विठ्ठलस्य अस्ति वा सेवायाः अस्ति वा? द्वयोपि। द्वयोः अपि भवेत्। सम्यक्। इदानीम् अत्र क्रियापदानि सन्ति। अधिकरणकारकं कस्य अस्ति? कस्य आधारः? कर्तुः वा कर्मणः वा इति वयम् उत्तराणि लिखामः। अत्र कस्यापि प्रश्नः अस्ति? महोदय नमस्कारः। प्रसादराव महोदय। क्रिया सर्वत्र ल्युट् प्रत्ययेन उक्तं, किन्तु पचन ओदनं पचति तत्र ल्युट् प्रयोगं नास्ति। किमर्थं महोदय? पाकक्रिया अस्ति, पचनक्रिया नास्ति, किमर्थं? पचनं पाकः द्वयोपि समानः अर्थः। तत्र प्रयोगः तथा लिखितवन्तः। शब्दः मम पठनम् इत्यत्र मम रुचिः अस्ति, अध्ययनम् इत्यत्र रुचिः भवति, अध्ययनं करोमि इति वदामि, तावदेव भेदः। आम्, धन्यवादः। पाकक्रिया पाचनक्रिया पचनक्रिया द्वयमपि समानमस्ति, भेदः नास्ति। आम्। अन्यः कोऽपि प्रश्नः अस्ति? शब्दे एव भेदः, अर्थे भेदः नास्ति। पचनं पाकः। अस्तु, इदानीम् अत्र सन्देहः आगतः स्यादेव। किं? तरति, तरणस्य आधारः अस्ति जलं। यतः तरणे जलं न भवति चेत् तरणं न भवति, आकाशः न भवति चेत् डयनं न भवति। सम्यक्। शयनस्य शय्या वा आसन्दः वा तल्पः वा भूमिः वा आधारः भवति। इदानीम् इच्छा अस्ति। इच्छा तु मानसिकरूपेण अस्ति। वयं भौतिकरूपेण आधारत्वं द्रष्टुं न शक्नुमः। पठने इच्छा अस्ति इति वयं वदामः, तत् अनुवाददृष्ट्या चदवटमुल्लो
इच्छा उन्दी कोरिका उन्दी इत्यत्र आधारत्वम् वयम् अवगच्छामः किन्तु भौतिकरूपेण आधारत्वं न दृश्यते अतः एषः आधारः त्रिविधः भवति इति वदति आधारः त्रिविधः प्रथमम् अभिव्यापकं चिन्तयामः द्वितीयम् औपश्लेषिकं तृतीयमस्ति वैषयिकम् औपश्लेषिकः आधारः अभिव्यापकः आधारः वैषयिकः आधारः इदानीम् अभिव्यापकं किमर्थम् इत्युक्ते उदाहरणं वदामि तिलेषु तैलम् अस्ति इति वाक्यं तिलं जानीमः खलु नुव्वुलु तिलेषु तैलम् अस्ति इति वाक्ये तैलं कुत्र भवति तिलस्य शिरोभागे भवति वा पृष्ठभागे भवति वा उपरि भवति वा अधः भवति वा कस्मिन् भागे भवति इत्युक्ते सर्वत्र सम्पूर्णव्याप्तं भवति तत्र सम्पूर्णं व्याप्तं भवति तस्य नाम अस्ति अभिव्यापकम् आधारः सर्वत्र भवति इदानीम् अहं सुखासने सोफा मध्ये उपविशामि अथवा भूमौ उपविशामि इति वाक्यं पश्यन्तु मम उपवेशनस्य आधारः भूमिः अस्ति किन्तु किम् अहं सम्पूर्णभूमिं व्याप्य उपविशामि वा न एकस्मिन् भागे उपविशामि यथा कटे उपविशति जले तरति जले तरणम् इत्युक्ते सम्पूर्णजलस्य आलोडनं न भवति खलु कस्मिंश्चित् भागे तिष्ठामि किन्तु जलं सम्पूर्णसरोवरे भवति अतः सः भवति उपश्लेषः नाम आधारः यः अस्ति तस्य कस्मिंश्चित् भागे आधारत्वं भवति सम्पूर्णतया व्याप्तं न भवति कर्ता वा कर्म वा एकस्मिन् भागे व्याप्तं भवति चेत् औपश्लेषिकः तदेव कर्ता अथवा कर्मा सम्पूर्णस्थानम् आश्रित्य यदि तिष्ठति तर्हि अभिव्यापकः एवं भौतिकरूपेण न दृश्यते विषयरूपेण वैषयिकः आधारः यथा श्रद्धा अस्ति अस्माकं कुत्र भवति मातरि श्रद्धा अस्ति संस्कृतौ श्रद्धा अस्ति भारते श्रद्धा अस्ति किं भारते कुत्रापि श्रद्धा दृश्यते वा न मानसिकरूपेण विषयरूपेण सा श्रद्धा भवति रुचिः दृष्टिः मम बाले दृष्टिः अस्ति इति वदामि किं दृष्टिः तस्य उपरि पतति वा यथा प्रकाशः वस्तु उपरि भवति तथा अस्माकं दृष्टिः अपि कस्मिंश्चित् बाले वा छात्रे वा पतति वा न पतति तद् भौतिकरूपेण वयं द्रष्टुं न शक्नुमः तत्रापि आधारः अस्ति दृष्टिः कियत्पर्यन्तं गतमस्ति इत्युक्ते बालस्य उपरि अस्ति अवधानं श्रद्धा कुत्र अस्ति बाले अस्ति इत्यादि विषयाः सन्ति ते औपश्लेषिकविषयाः कृपया एकक्षणं कृष्ण हलो कृष्ण చెప్పు లేట్ అవుతుందా మణికంఠ అన్నయ్య వస్తాడు మణికంఠ అన్నయ్యకి చెప్పి కాసేపు ఆగ్రహం వస్తాడు కాసేపు మణికంఠ అన్నయ్య వస్తాడు क्षम्यताम् एवम् आधारः त्रिधा भवति औपश्लेषिकः वैषयिकः अनन्तरं तृतीयं भवति अभिव्यापकः इति तत् एकैकं किञ्चित् पठामः औपश्लेषिकः इत्युक्ते सः आधारः यत्र आधेयस्य आधेयः नाम कर्ता अथवा कर्म आधेयस्य एकदेशेन व्याप्तिः बालः कटे उपविशति अत्र बालकः आधेयः कर्ता च सः कटस्य एकदेशे उपविशति न तु सम्पूर्णे कृत्स्नं नाम सम्पूर्णम् इत्यर्थः सम्पूर्णे न उपविशति एकस्मिन् स्थाने उपविशति इति तस्य तात्पर्यम् एवम् आधेयस्य एकदेशेन व्याप्तिरिति अयम् आधारः औपश्लेषिकः इति संस्कृतभारत्याः मुख्यकार्यालयः दिल्लीनगरे अस्ति संस्कृतभारत्याः
कार्यालयः दिल्लीनगरे अस्ति। किं दिल्लीनगरं सम्पूर्णं व्याप्य कार्यालयः तिष्ठति वा इत्युक्ते एकस्मिन् भागे एकस्मिन् स्थाने भवति। गङ्गानद्याः तीरे वाराणसी अस्ति। किं गङ्गानद्याः तीरं पूर्वभागे अपि भवति, उत्तरभागे अपि भवति, दक्षिणभागे अपि भवति। हिमालयतः आरभ्य वङ्गपर्यन्तं सम्पूर्णतीरप्रान्तः। किं सर्वत्र भवति वा इत्युक्ते न, तद् कस्मिंश्चित् भागे भवति इति तात्पर्यम्। अतः औपश्लेषिकः आधारः। अभिव्यापकः इत्युक्ते सः आधारः यत्र आधेयस्य सर्वदेशेन व्याप्तिः, नाम सम्पूर्णं व्याप्य तिष्ठति इति। तत्र तिलेषु तैलम् अस्ति उदाहरणम्। अत्र तैलम् आधेयं, कर्ता च, अत्र कर्तृ च इति नास्ति, कर्ता च इति करेक्षन् कुर्वन्तु। तच्च तिलेषु सर्वदेशे अस्ति, नाम तिलस्य पूर्वभागे, उत्तरभागे, उपरि, अधः सर्वत्र व्याप्तं भवति। किं वदामः? तैलम्। अतः सः एकस्मिन् स्थाने न भवति, सम्पूर्णे भवति। एवम् आधेयस्य एकदशेन व्याप्तिः अयम् आधारः अभिव्यापकः इति भवति। समुद्रजले लवणम् अस्ति। मणिकण्ठ కొంచెం లేట్ అవుతుంది, నేను వాట్సాప్ మెసేజ్ పెడతాను. समुद्रजले लवणम् अस्ति। लवणं कुत्र अस्ति? तीरप्रान्तजले अस्ति वा, मध्यप्रान्तजले अस्ति वा, आदौ अस्ति वा, अन्ते अस्ति वा इत्युक्ते समुद्रजले सर्वत्र लवणम् अस्ति। न, कृपया अहं प्रश्नं कृत्वा समयं ददामि, तदानीं वदन्तु। सर्वे वदन्तः सन्ति मम किञ्चित् किं वदामः, इयर्फोन् अस्ति खलु, अतः समस्या। तृतीयं वाक्यं पश्य। तस्य वचने माधुर्यम् अस्ति। माधुर्यं कुत्र अस्ति? प्रथमवचने अस्ति वा, अन्तिमवचने अस्ति वा? सम्पूर्णवाक्ये तस्य माधुर्यं भवति। अतः वचने माधुर्यं भवति। वस्तुतः एतेषु त्रिषु अपि आधारत्वम् अभिव्यापकम् अस्ति, सम्पूर्णे व्याप्तमस्ति। इदानीं वैषयिकं सः आधारः यत्र आधेयस्य विषयतादिना सम्बन्धः, विषयरूपेण सम्बन्धः भवति, न तु साक्षात् भौतिकरूपेण द्रष्टुं शक्नुमः। यदा वचने माधुर्यमस्ति इत्यपि वस्तुतः वयम् आधारत्वेन स्वीकर्तुं शक्नुमः, किन्तु सम्पूर्णं व्याप्तमस्ति इति उदाहरणत्वेन दत्तमस्ति। यथा माधुर्यं वचने वयं द्रष्टुं न शक्नुमः खलु, भौतिकरूपेण, विषयरूपेण एव अस्ति। तदपि उदाहरणम् अधः दद्मः चेत् इतोपि सम्यक् भवति, किन्तु वचनस्य सम्पूर्णस्य व्यापकं भवति इति तात्पर्यमस्ति। अग्रिमं सः आधारः यत्र आधेयस्य क्षम्यताम्, मम पठने इच्छा अस्ति। इच्छा कुत्र अस्ति? अभिव्यापकः वा वैषयिकः वा इत्युक्ते तथा भौतिकरूपेण वयं द्रष्टुं न शक्नुमः, विषयरूपेण श्रद्धा, इच्छा, भक्तिः, आदरः, एते सर्वेपि मानसिकरूपेण एवं वयं द्रष्टुं शक्नुमः, भौतिकरूपेण द्रष्टुं न शक्नुमः। तदेव विषयतादिना सम्बन्धः। अत्र इच्छा आधेया कर्त्री च, सा पठने विषयतया अस्ति। अत्र आस्ति इति अभवत्, तदपि किञ्चित् परिष्कुर्वन्तु, दोषः अस्ति। पठनविषये इच्छा अस्ति इति तात्पर्यम्। अतः अयम् आधारः वैषयिकः। भारतीयानाम् अस्माकं देवे श्रद्धा अस्ति। नलिन्याः क्रीडायां महती आसक्तिः अस्ति। एतानि सर्वाणि तादृशवाक्यानि सन्ति। अत्र कस्यापि सन्देहः स्यात् प्रष्टुं शक्नुवन्ति। महोदय, वदतु महोदय। कर्ता पदस्य नपुंसकलिङ्गरूपं किं भवति महोदय? कर्तृ। अत्र तैलम् आधेयं कर्तृ च इत्यत्र आधेयः तु आधेयम् इति नपुंसकलिङ्गे उक्तम्। अत्र तैलम् आधेयं कर्तृ च। आधेयः पुंलिङ्गे। अच्छा,
कर्ता इत्युक्ते पुंलिङ्गे, कर्तृ इति स्त्रीलिङ्गे, कर्तृ च इति नपुंसकलिङ्गस्य विशेषणत्वेन प्रयुक्तमस्ति। आम् अत्र प्रथमवाक्यं क्षम्यतां, कर्ता इति न परिष्कुर्वन्तु, सम्यगेव अस्ति। औपश्लेषिके पश्यन्तु, बालकः कर्ता, आधेयः पुंलिङ्गे, तैलं नपुंसकलिङ्गे, अतः आधेयं कर्तृ च। तृतीयवाक्ये इच्छा स्त्रीलिङ्गे, अतः आधेया कर्त्री च इति त्रिषु लिङ्गेषु अपि प्रदर्शितमस्ति। अतः कर्तृ च इति यदस्ति तत् करेक्षन् कुर्वन्तु इति उक्तवान्, करेक्षन् न कुर्वन्तु। इदानीं प्रसादराव महोदयस्य प्रश्नद्वारा अहम् एतद् अवधानं दत्तवान्। आधेयं नपुंसकलिङ्गे, आधेयः पुंलिङ्गे, आधेया स्त्रीलिङ्गे इति क्रमः। प्रसादराव महोदय स्पष्टं वा? आम् धन्यवादः। धन्यवादः। महोदय, तस्य वचने माधुर्यम् अस्ति इत्यपि वैषयिकसप्तमी वैषयिक अधिकरण अहं मध्ये उक्तवान्, भवती न श्रुतवती इति अवगतवान्। वैषयिकसप्तम्याः आधारसम्पत्तिः आरम्भसम्पत्तिः न महोदय, अभिव्यापकसप्तमी అభివ్యాపక అధికరణం కింద వచనే మాధుర్యం అస్తి అని ఇచ్చారు మహోదయ. అదేనమ్మా, నేను అక్కడ కన్నా ఇక్కడ ఉంటే బాగుంది చెప్పాను, మీరు వినలేదని నేను చెప్తున్నాను. క్షమితం మహోదయ. అంటే మధ్యలో మీరు పాఠం వినట్లేదు, ఎవరో వస్తే ఇంట్లో వాళ్ళతో మాట్లాడడం లేదు మహోదయ, వింటున్నా. ఈ విషయాన్ని నేను చెప్పాను. అభివ్యాపకంలో ఇచ్చి ఉన్నారు అంటే భావన దృష్ట్యా వచనంలో ముందర వాక్యంలోనో తర్వాత వాక్యంలో ఉంటే అన్ని వాక్యం పూర్తి వాక్యంలో ఉంటుందనే భావంతో ఇచ్చారు. కానీ వైషయిక ఆధారంగా ఇస్తే బాగుంటుంది అని చెబుతూ వైషయిక ఆధారాన్ని నేను మొదలుపెట్టాను. అస్తు అగ్రే చలామः. మమ వచనం శ్రూయతే ఖలు? మహోదయ, ఆధేయः అంటే అర్థం ఏం మహోదయ? ఆధారమును ఆశ్రయించినది ఆధేయము. ఆసందము ఆధారం, దానిలో ఆశ్రయించినది కర్త ఆధేయం అవుతుంది, లేదు కర్మ ఆధేయం అవుతుంది. ఏతదపి అహం ఉక్తవాన్. एवं यत् पाठितं तद् न अवगतं पृच्छन्ति आनन्दः भवति, न अवगतवन्तः प्रयत्नं करोमि इति, किन्तु यत् पाठितं तदेव पुनः पृच्छन्ति चेत् मम एव किञ्चित् अस्तु विषयं त्यजामि. अग्रे 18 पाठस्य 6 अभ्यासः. अधस्तनवाक्येषु कः आधारः, सः आधारः कीदृशः इति चिन्तयित्वा यथोदाहरणं कोष्ठकं पूरयेत. औपश्लेषिकाधारः वा, वैशेषिकः वा, अभिव्यापकः वा इति लेखनीयं. भारतीयानां संस्कृतभाषायाम् आसक्तिः अधिका. सः गुरुकुले वसति इत्यत्र गुरुकुले औपश्लेषिकः. आसक्तिः संस्कृतभाषायाम् अधिका. अत्र कीदृश आधारः? वैषयिकः. फले माधुर्यम् अस्ति. अभिव्यापकः. एतद् वाक्यम् उपरि दत्तं चेत् सम्यक् भवति स्म. वचने माधुर्यम् इति स्थाने फले माधुर्यम् अस्ति इति तत्र दत्तं चेत् सम्यक् भवति स्म. तत्रापि माधुर्यमेव, अत्रापि माधुर्यमेव. फलं वृक्षे अस्ति, कीदृश आधारः? औपश्लेषिकः. अर्चकः नद्यां स्नानं करोति, अत्र औपश्लेषिकः. सर्वे नूतनाः उत्तराणि वदन्तः सन्ति, प्राचीनाः मौनं तिष्ठन्ति. नूतनानाम् उत्साहः अधिकः अभवत्, प्राचीनानां तु परीक्षायाः भीतिः वा अथवा परीक्षायाः उपरि भीतिः न महोदय, ताः सर्वे अपि अन्म्यूट् कृत्वा वदन्ति, अतः वयं सर्वेपि स्थगिताः महोदय. अतः किञ्चित् मम पुनः प्रार्थना अस्ति, ये नूतनाः सन्ति ते कृपया म्यूट् मध्ये अधिकतया भवन्तु. यदि ते न वदन्ति भवन्तः वदन्तु. भवन्तः वदन्ति चेत् ते सङ्कोचं कुर्वन्तः सन्ति इति भावम् अहं बहुवारं वदन् अस्मि. अन्तिमकक्षा अस्ति, अतः तु अहम् अधिकं वक्तुं न शक्नोमि. अस्तु, इदानीम् अग्रे चलामः. अग्रिमः वाक्यमस्ति, बालिकायाः गाने अभिलाषः अस्ति. अभिलाषः वैषयिकः.
आकाशे चन्द्रः शोभते। औपश्यसि औपश्यसि। इदानीम् अग्रिमम् एतावता वयं करणकारकं सम्प्रदानकारकम् अपादानकारकम् अधिकरणकारकम् इति पठितवन्तः। एतेषां प्रयोगः किञ्चित् न्यूनं भवति। अत्यल्पं भवति सम्प्रदानकारकस्य, अनन्तरं न्यूनं भवति अपादानकारकस्य, अनन्तरं न्यूनं भवति आधारस्य, अनन्तरं न्यूनं भवति करणस्य। नाम प्रयोगदृष्ट्या वाक्येषु 100 वाक्यानि वदामः चेत् तत्र पश्यामः चेत् अधिकप्रयोगः कर्तृकारकस्य, अनन्तरं कर्म, अनन्तरं करणम्, अनन्तरम् अधिकरणम्, अनन्तरम् अपादानम्, अनन्तरं सम्प्रदानं। सम्प्रदानं सर्वान्ते भवति, अपादानं च द्वयोः प्रयोगः अति न्यूनः भवति। एतानि वाक्यानि परिशीलयेत्। इदानीं वयं कर्तृकारकं पठामः। एतानि वाक्यानि परिशीलयता। रामकृष्णः ओदनं पचति, शिवरामः वार्तां पठति, गणेशः चित्राणि लिखति। एतेषु वाक्येषु रामकृष्णस्य पाकक्रियायां, शिवरामस्य पठनक्रियायां, गणेशस्य लेखनक्रियायां च स्वातन्त्र्येण अन्वयः। स्वातन्त्र्येण इत्युक्ते पचति। कः पचति? रामकृष्णः। रामकृष्णः पाकक्रियायाः निर्वाहकः अस्ति स्वयम्। ओदनं स्वयं निर्वहणं न भवति, अपि तु रामकृष्णद्वारा तस्य निर्माणं भवति। अतः स्वतन्त्रः अस्ति रामकृष्णः। ओदनं स्वतन्त्रं नास्ति, रामकृष्णेन अभीष्टमस्ति ओदनं। पाकं ओदनस्य भवतु पाकः इति रामकृष्णस्य अभीष्टम्, इच्छा ओदने अस्ति। अतः इच्छायाः आधारः कर्मकारकम् इति अग्रे पठामः। किन्तु पाकक्रियायाः निर्वाहकः रामकृष्णः, पठनक्रियायाः निर्वाहकः स्वतन्त्रः शिवरामः। वार्तां पठति, पठने वार्तापि अस्ति, शिवरामोपि अस्ति, किन्तु वार्ता स्वतन्त्रा नास्ति, शिवरामः स्वतन्त्रः अस्ति। गणेशः चित्राणि लिखति। कः लिखति? गणेशः। गणेशः कानि लिखति? चित्राणि लिखति इति साक्षात् गणेशस्य अन्वयः लेखनक्रियायामस्ति, चित्राणि इत्यस्य अन्वयः गणेशद्वारा भवति इति तात्पर्यम्। अतः रामकृष्णः, शिवरामः, गणेशः च कर्तृकारकं, स्वतन्त्राः ये भवन्ति क्रियानिर्वहणे ते कर्तृपदं कर्तृकारकं भवन्ति इति तात्पर्यम्। जानीते, क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः कर्ता। यः स्वतन्त्ररूपेण क्रियां निर्वर्तयति सः कर्ता। तस्य सूत्रमस्ति, पाणिनीयं सूत्रं, स्वतन्त्रः कर्ता। स्वतन्त्रः क्रियानिर्वहणे यः स्वतन्त्रः भवति, स्वातन्त्र्येण क्रियां निर्वहति, सः कर्ता इति। अधुना कर्तुः का विभक्तिः भवेत् इति प्रश्नः प्रस्तुतः। सूत्रं तु वदति कर्तुः तृतीया विभक्तिः। पाणिनीयं सूत्रं वयं पठितवन्तः करणकारके, कर्तृकरणयोः तृतीया इति। यदि एवं स्यात् रामकृष्णेन, शिवरामेण, गणेशेन इति भवेत्। कर्तृकारकस्य प्रथमाविभक्तिविधायकं सूत्रं पाणिनीयं नास्ति। तर्हि एतानि एवं वाक्यानि भवेयुः, किन्तु लोके एवं न सन्ति। रामकृष्णः पचति, शिवरामः पचति, गणेशः पचति इति वाक्यानि। तत् कथं? पाणिनीयम् अष्टाध्यायीं भवन्तः पश्यन्ति चेत् कर्तुः प्रथमा विभक्तिः भवति इति सूत्रं नास्ति। कर्तुः तृतीया, करणे तृतीया, कर्मणि द्वितीया, अपादाने पञ्चमी इति विभक्तयः सन्ति तस्य कारकस्य, किन्तु कर्तुः प्रथमा इति सूत्रं नास्ति। तत् कथं? तर्हि एतज्ज्ञानाय आदौ अस्माभिः अन्यदपि किञ्चित् अवगन्तव्यमस्ति। क्रियापदस्य विषये अस्माभिः अवगन्तव्यमस्ति। पठति, लिखति, पश्यति एतं विषयं कर्मणि प्रयोगविषये वयं किञ्चिदिव पठितवन्तः, यद् वयम् अग्रे पठामः कर्तरि कर्मणि प्रयोगविषये। तदेव पुनः अत्र स्मारणं, क्रियापदस्य परिचयः, क्रियापदस्य भागानां परिचयः, तेन सह कारकस्य सम्बन्धदर्शनम् इति अत्र भवति।
जागरूकतया पश्यन्तु। पठति, लिखति, पश्यति एतानि क्रियापदानि वयं जानीमः। तत्र प्रत्येकं क्रियापदे त्रयः अंशाः भवन्ति। एकः अस्ति पठधातुः, ति इति प्रत्ययः, मध्ये विकरणप्रत्ययः इति त्रयः अंशाः। तत्र पुनः धातोः अत्र पुनः किञ्चित् स्पष्टं वदामि। प्रत्येकं क्रियापदस्य त्रयः अंशाः। प्रथमं धातुः, द्वितीयं विकरणप्रत्ययः, तृतीयम् आख्यातप्रत्ययः इति वयं वदामः, अथवा तिङ् प्रत्ययः इति वयं वदामः। तिङ् इत्युक्ते तिप्तसि इति नव, तातां झ इति नव, परस्मैपदी नवप्रत्ययः, आत्मनेपदी नवप्रत्ययः। अत्र प्रथमं धातुः अस्ति, द्वितीयभागः अस्ति विकरणप्रत्ययः। विकरणप्रत्ययः इत्युक्ते धातूनां 10 गणाः सन्ति। कति गणाः सन्ति? 10। प्रत्येकं गणस्य एकः विकरणप्रत्ययः भवति। नाम गणस्य स्वरूपं तेन ज्ञायते। यथा पठति, लिखति, भवति इत्यत्र सर्वत्र तीतः पूर्वम् आ श्रूयते। जानाति, क्रीणाति इत्यत्र किं श्रूयते? ना श्रूयते। ना न इत्यत्र अस्ति। न अस्ति वा? न वा? प्रथमम् अस्ति महोदय। ज्ञा धातुः जानाति, क्री धातुः क्रीणाति, किं श्रूयते इदानीं वदतु? न अस्ति, न तु आ। न तृतीयम् अन्यदेकम् उदाहरणं, करोति, जुहोति, तनोति इत्यत्र उ आगच्छति। भवन्तः परिशीलयन्तु, अहं पृच्छामि चेत् वदन्तु। तनोति, करोति इत्यत्र वु इति आगच्छति, अनन्तरं तस्य गुणः वो भवति। यद् आगच्छति किम्? उ आगच्छति, तत् तस्य गणस्य विकरणप्रत्ययः। चोरयति, कथयति इत्यत्र वयं पठितवन्तः। णिच् इति प्रत्ययः आसीत्। दशमः गणः यः आसीत् चुरादिगणः, तत्र णिच् इति भवति। णिच् मध्ये अया इति रूपम् आगच्छति। एतदपि वयं पठितवन्तः। ददाति, जुहोति, दधाति इत्यत्र वस्तुतः विकरणप्रत्ययः न दृश्यते, किन्तु विकरणप्रत्ययकारणेन धातोः द्वित्वं भवति। लट् लकारे अपि द्वित्वं भवति। उदाहरणं पश्यन्तु। जुहोति, हु धातुः, हु इति भवति, जुहोति इति भवति। ददाति, दा धातुः द्वित्वं, दधाति द्वित्वम्, एवं द्वित्वं भवति। अत्र पृथक् विकरणप्रत्ययः न भवति, किन्तु विकरणप्रत्ययस्य कारणेन धातोः द्वित्वं भवति इति व्यवस्था। एवं दशगणानामपि 10 प्रकारकविकरणप्रत्ययाः सन्ति। पुनः वदामि, 10 गणानां 10 विकरणप्रत्ययाः भवन्ति। विकरणप्रत्ययस्य प्रयोजनं गणव्यवस्थानिमित्तं, न तु अर्थदृष्ट्या। अर्थस्य विकरणप्रत्ययस्य कोऽपि सम्बन्धः नास्ति। धातोः प्रत्ययस्य, धातोः विकरणप्रत्ययस्य प्रत्ययस्य कोऽपि सम्बन्धः नास्ति। विकरणप्रत्ययस्य सम्बन्धः केन अस्ति? గణేన సహా అస్తి. ఏ గణానికి సంబంధించినది ఈ ధాతువు అని తెలుసుకోవడం కోసం వికరణ ప్రత్యయం. అంటే 10 గణాలలో 10 వికరణ ప్రత్యయాలు పృథక్ వేరువేరుగా ఉన్నాయి. తస్మిన్ విషये అగ్రే యదా సమయः भवति పశ్యామः. తదేవ లిఖితమస్తి అధः పశ్యంతు. ధాతోః అర్థద్వయం. 3 భాగాలు ఉన్నాయి కదా. 3 భాగాల్లో ధాతువునకు అర్థాలు 2. ఏకం తు ఫలం, ద్వితీయం వ్యాపారः. ఫలం ఇత్యుక్తే కిం? తత్ క్రియానంతరం యద్ దృశ్యతే. ఉదాహరణార్థం పచతి इति क्रियापदे पचन कार्यं समाप्तं फलं प्राप्तवन्तः इति कदा वयम् अवगच्छामः? वदन्तु. कार्यं सफलं भवति चेत् महोदय तदेव कदा सफलमिति निर्णयं कुर्मः वयं.
విక్లీకరణం ఆర్ మెత్తబడడం. तत्र अन्नं खादितुं योग्यं भवेत् तदा खलु पाकः समाप्तः इति वयं वदामः. शाकमपि खादितुं योग्यं भवेत्, रोटिका अपि खादितुं योग्या भवेत्. तद् खादनयोग्यता. अपक्वं चेत् खादितुं योग्यं नास्ति, तत् न खादामः वयं. तदानीं पाकः असम्पूर्णः खलु, मध्यलोने मोदलुपेट्टेस्तानु, मध्यलोने दिंपेस्तानु. कदा पाकक्रिया समाप्ता इत्युक्ते खादनयोग्यता प्राप्तिः फलम् अस्ति पचनधातोः. गच्छति गमनं समाप्तम् इति कदा वदामः वयम् इत्युक्ते पूर्वध्यानं त्यजामः आरम्भे एव, किन्तु उत्तरस्थानं यत् लक्ष्यमस्ति तस्य प्राप्तेः अनन्तरं गमनक्रिया समाप्ता भवति. विद्यालयं गच्छति इति क्रिया कदा समाप्ता भवति इत्युक्ते विद्यालयप्राप्तेः परं, तदेव उच्यते उत्तरदेशसंयोगः, तस्य फलं. विक्लितिः इति एकं टर्मिनालजि वदामः, तद् खादितुं योग्यता, खादनयोग्यता इति वयं वदामः विक्लितिः. एतत् सर्वं किं भवति? फलम्. एवं प्रत्येकं धातोः किञ्चित् फलं भवति. छात्रः पठति, कदा पठति? अवगमनपर्यन्तं पठनं करोति सः. पुस्तकं पिधाय उत्थानं पठनं समाप्तमिति न. पठधातोः फलं, लाभः, प्रयोजनं किम् इत्युक्ते अवगमनं, तस्य कौशलप्राप्तिः इति भवति. श्लोकं पठति इत्युक्ते श्लोकस्मरणपर्यन्तं पठति, तत् फलमस्ति तस्य धातोः. तर्हि व्यापारः इत्युक्ते किं? तत् फलं प्राप्तुं वयं यद् यद् कार्यं कुर्मः सः व्यापारः. इदानीं खादनयोग्यता अन्ये भवेत्, तर्हि किं करणीयं? केवलं चुल्यां स्थापयामः चेत् पर्याप्तं नास्ति. प्रथमं तण्डुलं स्वीकुर्मः, स्वच्छं कुर्मः, जलं स्थापयामः, प्रक्षालयामः, पात्रे पर्याप्तं जलं, अन्नं तण्डुलं स्थापयामः, पर्याप्तं जलं स्थापयामः, चुल्याः उपरि स्थापयामः, ग्यास् सिलेण्डर् स्वीकुर्मः, ज्वालयामः, अनन्तरं यदा क्वथनं भवति मध्ये तत् स्थगयामः, न्यूनीकुर्मः, आवश्यकं चेत् जलं पुनः पूरयामः, खादितुं योग्यमस्ति वा इति परीक्ष्य अनन्तरम् अधः अवतारयामः. तावत्पर्यन्तं 10, 15, 20 कार्याणि भवन्ति. एतत् सर्वं कार्यं मिलित्वा पचधातोः व्यापारः इति उच्यते. एवमेव गमनम् इति वयं वदामः. छात्रः विद्यालयं गच्छति इति क्रियापदेपि गच्छति इत्युक्ते हस्तचालनम् एव नास्ति, पादचालनमेव नास्ति. गृहात् बहिर्गच्छति, पादरक्षां धरति, स्यूतं स्वीकरोति, अनन्तरम् एकं पदं उत्थापयति, द्वितीयपादं स्थापयति, आटोयाने चेत् आटोयाने उपविशति, आटोयानात् अवतरति, विद्यालये प्रविशति. एवं बहुविधकार्याणि भवन्ति गमनक्रियायां. यथा अहम् इतः ग्रामं गच्छामि इत्युक्ते ग्रामगमनपर्यन्तं यानि कार्याणि करोमि तत्सर्वं मिलित्वा व्यापारः भवति. आटो स्वीकरणं, बस् आरोहणं, बस् अवतरणं, पुनः आटो स्वीकरणं, पुनः गृहप्राप्तिः, सोपानानाम् आरोहणं, सोपानानाम् अवतरणम्, एतत् सर्वं नाम अभीष्टस्थानप्राप्तिपर्यन्तं తదనుగుణం యద్యత్ కార్యం కుర్మః, దానికి సంబంధించిన ఏవైతే పనులు చేస్తాం, మధ్యలో మొబైల్ చూడడం అనేటువంటిది, ఎవరితోనో మాట్లాడడం అనేటువంటిది గమనానికి సంబంధించిన వ్యాపారం కాదు. గమనానికి సంబంధించి అంటే ఆ దేశాన్ని చేరుకోవడానికి మనం ఏవైతే పనులు చేస్తామో వాటన్నింటికి వ్యాపారము అని పేరు. ఫలము వ్యాపారం ప్రత్యేకం ధాతోః భవతి. పచతి ఇత్యత్ర ఫలం భవతి, खादनयोग्यता सम्पादनं, तत् प्राप्तुम् अभीष्टकार्याणि. गमनं गच्छति इत्यत्र उत्तरदेशप्राप्तिः फलं, तन्निमित्तम् अभीष्टकार्याणि व्यापारः इति अर्थद्वयं प्रत्येकं धातोः भवति. पश्यति, नयति, आनयति, सर्वत्रापि एतद् भवत्येव. అంటే మనం ఏం పని చేసినా కూడా పని దాని ద్వారా అవసరమైనటువంటి ప్రయోజనము ఫలం ఈ రెండు కంపల్సరీ ప్రతి ధాతువులోనూ ఉంటాయి. ఫలప్రాప్తి పర్యంతం తత్కార్యం భవతి. ఫలం ప్రాప్తం తరి భూతకాలం. పాకం కృతవాన్ ఇది వాక్యం. వ్యాపారం నా ఆరబ్ధవాన్ ఇతోపి
श्वः करिष्यति सः, तर्हि तद् किं भवति, व्यापारः न आरब्धः, तर्हि तद् भविष्यत्काले भवति। इदानीं गमनं सः कुर्वन्नस्ति, वर्तमानकाले गच्छन्नस्ति, विद्यालयं गच्छति, विद्यालयं प्राप्तवान्, तर्हि क्रियापदं भूतकाले भवति, विद्यालयं गतवान् इति वयं वदामः। इदानीं न गच्छति, सः श्वः प्रातः गमिष्यति, तर्हि तद् भविष्यत्काले। व्यापारः यदा भवति तद् वर्तमानकालं, व्यापारः समाप्तः चेत् भूतकालः, व्यापारः भविष्यति चेत् भविष्यत्कालः। व्यापारं भवान् करोतु इति वदति चेत् लोट् लकारः, भवान् एतत् करोतु इति लोट् लकारः। एवं व्यापारस्य स्वरूपानुसारं वयं वर्तमानकाले, भूतकाले, भविष्यत्काले, लोट् लकारे च वाक्यप्रयोगं कुर्मः। एतावत्पर्यन्तं स्पष्टमस्ति फलव्यापारयोः विषये? धन्यवादः आं वा न? आं महोदय, अवगम्यते महोदय। उत्तमम्। इदानीं विकरणप्रत्ययविषयः उक्तवान्। 2000 धातवः सन्ति, 10 गणाः सन्ति। कः धातुः कस्मिन् गणे अस्ति इति दर्शनार्थं गणव्यवस्थानिमित्तं विकरणप्रत्ययः। अतः विकरणप्रत्ययस्य अर्थः कोऽपि न भवति। विकरणप्रत्ययाనికి ఎటువంటి అర్థము ఉండదు. तिङ् प्रत्ययः यः अस्ति तस्य प्रयोगः त्रिधा भवति। कर्तरि तिङ्, कर्मणि तिङ्, भावे तिङ् इति। कर्तरि तिङ् प्रत्ययः, कर्मणि तिङ् प्रत्ययः, भावे तिङ् प्रत्ययः। कर्तरि तिङ् प्रत्ययः इत्युक्ते परस्मैपदी प्रत्ययाः अपि भवन्ति, आत्मनेपदी प्रत्ययाः भवन्ति। तस्य 5 अर्थाः सन्ति। एकं कर्ता, द्वितीयं कालः, यथा गच्छति, गमिष्यति, गच्छतु, गतवान्, गच्छेत्। लकारः परिवर्तितः, प्रत्ययोपि परिवर्तितः, तर्हि प्रत्ययस्य अर्थः अस्ति कालः। वर्तमानकालः, भूतकालः, भविष्यत्कालः, एतत् प्रत्ययद्वारा ज्ञातः भवति। अनन्तरं संख्या, गच्छति, गच्छतः, गच्छन्ति, पठति, पठतः, पठन्ति। संख्यामपि वदामः वयम्। एकः चेत् गच्छति, द्वौ चेत् गच्छतः, बहवः चेत् गच्छन्ति। एवं 3 अर्थाः भवन्ति। कस्य? कर्तरि तिङ् प्रत्ययस्य। कर्तरि तिङ् प्रत्ययस्य कर्ता, कालः, संख्या इति। कर्मणि अथवा भावे तिङ् प्रत्ययस्यापि अर्थाः भवन्ति। कर्मणि प्रयोगे तिङ् प्रत्ययस्य, अत्र तिङ् प्रत्यये आत्मनेपदी प्रत्ययाः एव भवन्ति, परस्मैपदी प्रत्ययाः न भवन्ति। तत्र कर्म, कर्ता अत्र नागच्छति। कर्मणि तिङ् प्रत्यये कर्ता नागच्छति, कर्म आगच्छति। नाम कस्यापि मैक् आनस्य पश्यन्तु, प्रतिध्वनिः आगच्छति। कर्मणि प्रयोगे, कर्मणि प्रत्यये प्रत्ययद्वारा कर्ता न सूच्यते, कर्म सूच्यते। कालः तु अस्ति एव, गम्यते अधुना, अगम्यत भूतकाले, गमिष्यते भविष्यत्काले, गम्यतां लोट् लकारः, लकारः कालः अस्ति एव। कर्मणि अपि कालः भवति, कर्तरि अपि कालः भवति। अनन्तरं संख्या, कर्मणः संख्याम् अत्र सूचयति। विद्यालयः एकः गम्यते, विद्यालयौ गम्यते, विद्यालयाः गम्यन्ते। फलं खाद्यते, फले खाद्येते, फलानि खाद्यन्ते। कर्मणः संख्यामपि प्रत्ययं सूचयति। एते 3 अर्थाः सन्ति। भावे प्रयोगे तिङ् प्रत्ययस्य भावः, कालः, अर्थः, संख्या न भवति। किमर्थं? कर्मपदं नास्ति, अतः एव भावस्य संख्या न भवति। भावः एकः एव भवति। निद्रा, तन्द्रा, श्रद्धा इत्यादयः भावाः, तस्य संख्याविभागः न भवति। मम निद्रा अस्ति, निद्राः सन्ति इति वयं न वदामः खलु। निद्रा अस्ति, श्रद्धा अस्ति, आदरः अस्ति, एते सर्वेपि भाववाचकशब्दाः। ते भावाः संख्यया न गण्यन्ते। अतः भावे प्रयोगे केवलम् अर्थत्वं। भावः, कालः। यथा भूयते, मया भूयते, मया अभूयत भूतकाले, मया भविष्यते भविष्यत्काले। एवं कालः, भावः। एतदेव अत्र सचित्रं दर्शितमस्ति। पाचकः ओदनं पचति इत्यत्र पच धातुः, फलं व्यापारः। आ इति विकरणप्रत्ययः, तस्य कोऽपि अर्थः नास्ति। ति ते इत्यत्र कर्ता, कालः, संख्या च।
कर्मणि प्रयोगे पाचकेन ओदनः पच्यते इत्यत्र सर्वत्र विकरणप्रत्ययः या एव भवति। कर्तरिप्रयोगे दशगणेषु विकरणप्रत्ययाः भिन्नाः, किन्तु कर्मणि प्रयोगे सर्वत्र प्रत्ययः या एव भवति। गणपरिवर्तने चेदपि विकरणप्रत्ययस्य परिवर्तनं न भवति, या एव भवति। तर्हि याते इति प्रत्ययद्वयस्य मिलित्वा अर्थः अस्ति कर्म कालः संख्या, भावे प्रयोगे भावः कालः च। एतावत्पर्यन्तं स्पष्टमस्ति? कस्यापि सन्देहः अस्ति? महोदय भावे कर्तृ नास्ति वा महोदय? मया इति कर्तृः अस्ति खलु महोदय, मया। तर्हि कर्मणि प्रयोगे अपि कर्ता भवेत् खलु, किमर्थं नास्ति तत्र? तत्र कर्म एव प्राधान्यं खलु, अतः अत्रापि भावः एव प्राधान्यं। धन्यवादः महोदय। कर्मणि प्रयोगे क्रियापदेन कर्म सूच्यते, न तु कर्ता। कर्तरि प्रयोगे कर्म न सूच्यते, कर्ता अर्थः, प्रत्ययस्य अर्थः कः? कर्ता। पचति कः? पाचकः। पाचकः किं पचति? अन्नं पचति। पाचकः केन पचति? पात्रेण पचति। पाचकः कस्मै पचति? बालाय पचति। पाचकः कस्मिन् पचति? महानसे पचति। पचति इति कर्ता एव। पच्यते, किं पच्यते? ओदनः पच्यते। ओदनः केन पच्यते? पाचकेन। ओदनः केन पच्यते? पात्रेण पच्यते। ओदनः कस्मै पच्यते? बालाय पच्यते। ओदनः कस्मिन् पच्यते? महानसे पच्यते। अत्र पच्यते इज इक्वल टू कर्म, न तु कर्ता। पचति इज इक्वल टू कर्ता, न तु कर्म। एवं भूयते इत्यत्र भावः एव अस्ति, न तु कर्म अथवा कर्ता। कर्मणि प्रयोगविशेषः आगतः एव अस्ति। अस्तु, तत्र ते इति प्रत्ययस्य अर्थः अस्ति भावः, अनन्तरं कालः। अत्र अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? सम्यक्। इदानीं रामकृष्णः ओदनं पचति इत्यस्मिन् वाक्ये, प्रकृतवाक्यम् इत्युक्ते प्रेजेण्ट् सेण्टेन्स् इत्यर्थः। प्रकृतवाक्ये अस्माकं प्रथमं वाक्यमस्ति रामकृष्णः ओदनं पचति कर्तरि, रामकृष्णेन ओदनः पच्यते इति कर्मणि। तत्र कर्तरि प्रयोगं स्वीकुर्मः। पचति इत्यत्र वर्तमानेन ति इति तिङ् प्रत्ययेन, वर्तमानेन इत्युक्ते विद्यमानेन, उन्नटुवन्टि इत्यर्थः। प्रेजेण्ट् कण्टिन्यूस् टेन्स् इति न, प्रेजेण्ट् टेन्स् इति अर्थः न। वर्तमानेन इत्युक्ते विद्यमानेन ति इति प्रत्ययेन उन्नटुवन्टि इत्यर्थः। वर्तमान इति शब्दस्य उन्नटुवन्टि इत्यपि अर्थः अस्ति, प्रेजेण्ट् इत्यपि अर्थः अस्ति। अत्र विद्यमानति प्रत्ययेन कर्ता उक्तः। उक्तः इत्युक्ते अभिहितः, निर्दिष्टः, प्रोक्तः, सूचितः, एते सर्वेपि अर्थाः सन्ति। पचति इति पदेन ति इति प्रत्ययेन कर्ता रामकृष्णः उक्तः अस्ति। उक्तः इत्युक्ते अभिहितः, अभिहितः इत्युक्ते सूचितः, निर्दिष्टः। कर्मपदं निर्दिष्टं नास्ति पचति इत्यत्र। ओदनः पच्यते इत्यत्र पच्यते इति पदेन ओदनः अभिहितः, कर्मपदम् अभिहितम् अथवा निर्दिष्टम् अथवा सूचितम् अथवा उक्तं, चप्पबडिनदि, सूचिंपबडिनदि इत्यर्थः। लोके एकम् अर्थं बोधयितुम् एकं पदम् उपयुज्यते। वाक्ये एकं पदं बोधयितुम् एकम् अर्थं बोधयितुम् एकं पदम् उच्यते। तमेव अर्थं बोधयितुं द्वितीयस्य पदस्य प्रयोगः न क्रियते। यद्यपि सुन्दरः रामः इति वयं वदामः, रामः इत्यर्थं राममेव बोधयति, तस्य गुणं बोधयति सुन्दरः इति पदं। तस्य अपरं विशेषणं वदति। रामः रामः इति द्विवारं कथनं नावश्यकमस्ति पदद्वयस्य। तथैव ति इति पदं कर्तारं बोधयति, तस्य अर्थः स्पष्टः अस्ति। एवं सति अत्रापि कर्तृरूपम् अर्थं बोधयितुं तिङ् प्रत्ययः अस्माभिः प्रयुक्तः अस्ति। तिङ् प्रत्ययेन कः अभिहितः अस्ति? कर्ता। अभिहितशब्दस्य अर्थम् अहम् उक्तवान्, सूचितः, निर्दिष्टः, उक्तः इत्यादयः अर्थाः सन्ति।
अतः पुनः कर्तारं बोधयितुम् अन्यस्याः विभक्तेः प्रयोगो नावश्यकः। अतः इदानीम् एतस्य वाक्यस्य किञ्चित् भावम् अवगच्छन्तु। कर्तृकरणयोः तृतीया इति सूत्रं। किं? कर्तृकरणयोः तृतीया। कर्तुः करणे च तृतीया भवति, कर्मणि द्वितीया, कर्मपदस्य द्वितीया भवति। एवम् अपादाने पञ्चमी, सम्प्रदाने चतुर्थी, अधिकरणे सप्तमी, एवं सूत्राणि सन्ति पाणिनिना। नाम अस्मिन् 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 एषा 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 विभक्तिः भवति इति निर्दिष्टं। किन्तु वाक्ये क्रियापदेन यत् सूचितमस्ति तद् सम्प्रदानं भवतु, अधिकरणं भवतु, कर्म भवतु, कर्ता भवतु, करणं भवतु, तस्य प्रथमा एव करणीया इति नियमः। तदेव अभिहिते प्रथमा इति नियमः। पुनः कर्तारं बोधयितुम् अन्यस्याः विभक्तेः प्रयोगो नावश्यकः, नाम सूत्रं नावश्यकम्। अतः कर्तृकरणयोः तृतीया इति सूत्रस्य अत्र अवसरः नास्ति। कर्तरि अनभिहिते एव तृतीया, नाम इदानीम् एतद् वाक्यम् अवगच्छन्तु। कर्तृकरणयोः तृतीया इति तृतीया विभक्तिं निर्दिशति पाणिनिः। कदा इत्युक्ते अभिहिते चेत् प्रथमा एव, అనభిహితే తృతీయ. ఈ అనభిహితే అనేటువంటిది పాణినీయం సూత్రం. ఎక్కడెక్కడ వస్తుందంటే ప్రతి సూత్రంలోనూ ఇది వస్తుంది. అనభిహితే అంటే వాక్యంలో ఉన్నటువంటి తింగ్ ప్రత్యయము ద్వారా చెప్పబడి ఉన్నట్లయితే ప్రథమా విభక్తి. అది కర్త కావచ్చు, కర్మ కావచ్చు, సంప్రదానం కావచ్చు, అపాదానం కావచ్చు. అనభిహితమైనట్లయితే కర్మకు ద్వితీయ, అనభిహితమైతే కర్తకు తృతీయ. అనభిహితం అంటే చెప్పబడకపోతే చతుర్థి, పంచమి, షష్ఠి ఈ విభక్తులు వస్తాయి ఆ ఆకారకాన్ని. ఒకవేళ క్రియాపదం ద్వారా కర్త చెప్పబడింది, సో కర్తకే విభక్తి ప్రథమ. కర్మ చెప్పబడింది కర్మని ప్రయోగంలో, అక్కడే విభక్తి రావాలి కర్మకి ప్రథమ. దాన్నేమో అభిహితం అంటాం. అభిహితమైనట్లయితే ప్రథమా విభక్తి. అనభిహితే ద్వితీయ, తృతీయ, చతుర్థి, పంచమి, సప్తమి ఏవం క్రమः अस्ति पाणिनीय व्यवस्थायां. सूत्रं किमस्ति? अनभिहिते इति सूत्रम्. अवश्यं चेत् लिखन्तु. अनभिहिते, अनभिहिते कर्मणि द्वितीया, अनभिहिते कर्तृकरणयोः तृतीया, अनभिहिते संप्रदाने का विभक्तिः? चतुर्थी. अनभिहिते अपादाने का विभक्तिः? पंचमी. अभिहिते अधिकरणे का विभक्तिः? सप्तमी. अभिहिते कर्तरि का विभक्तिः? अभिहिते कर्मणि का विभक्तिः? प्रथमा विभक्ति. प्रथमा. अभिहिते అభిహితమైనట్లయితే దేని కారకానికైనా కూడా ప్రథమే. అనభిహితే అనేటువంటిది ద్వితీయ, తృతీయ, చతుర్థి, పంచమి, షష్ఠికి అన్వయము. అందుకని జాగ్రత్త ఉండండి. అభిహితే కర్తరి ప్రథమ, అభిహితే కర్మణి ద్వితీయ. ప్రథమ. బండ గుర్తు రాసుకోండి. అభిహితే ప్రథమ, అనభిహితే ద్వితీయ. ప్రశ్న వినండి. అభిహితే ప్రథమా ఏవ తద్ యత్కిమపి కారకం భవతు ఇది వ్యవస్థ. అందుకనే కర్తరి ప్రయోగంలో అభిహితము కాబట్టి కర్తకు ప్రథమ, అభిహితము కాబట్టి కర్మని ప్రయోగంలో కర్మకు ప్రథమ. కర్తృపదం అభిహితం కాదు కాబట్టి అక్కడ ఏ విభక్తి వస్తుంది? అనభిహితే కర్తరి తృతీయ. తృతీయ. సూత్రం కర్తృకరణయోః తృతీయ. కొన్ని సందర్భాలలో కరణము, సంప్రదానం, అపాదానాలు కూడా కొన్ని ప్రత్యయాల ద్వారా చెప్పబడతాయి. అక్కడ ఆ కారకాలకు కూడా ప్రథమా విభక్తి వస్తుంది. అది సందర్భాన్ని బట్టి తర్వాత నేను ఇంకొక పాఠంలో చూడొచ్చు. అభిహితం అంటే వాక్యంలో ఉన్నటువంటి ప్రత్యయము ద్వారా, తింగ్ ప్రత్యయం కావచ్చు, కృతు ప్రత్యయాల ద్వారా కూడా కొన్ని చోట్ల వస్తాయి. ఆ తర్వాత చూద్దాం. ప్రత్యయం ద్వారా ఏదైతే చెప్పబడుతుందో దానికి
ముఖ్య క్రియాపదం చెప్పబడుతుందో దానికి ప్రథమా విభక్తి. అది కర్త కావచ్చు, కర్మ అయినా అవ్వచ్చు. అభిహితము కాని పక్షంలో కర్తకు ఏ విభక్తి వస్తుంది? తృతీయ వస్తుంది. అనభిహితే కర్మకి ఏ విభక్తి వస్తుంది? అనభిహితంలో అనభిహితే द्वितीया भवन्तः मुखे समाधानं स्थापितवन्तः, प्रश्नं न शृण्वन्तः सन्ति. अभिहिते कर्तरि का विभक्तिः? प्रथमा अभिहिते कर्मणि का विभक्तिः? अनभिहिते कर्तरि का विभक्तिः? अनभिहिते आधारस्य का विभक्तिः? सप्तमी सप्तमी రెడీగా ఆన్సర్ నోట్లో పెట్టుకుని టకటకా చెప్పేస్తున్నారు వినకుండానే, అదే సమస్య. అసలు అనభిహితే కర్తుః కా విభక్తిః? తృతీయ విభక్తి. పునః అనభిహితే కరణస్య కా విభక్తిః? అనభిహితే కర్తుః కా విభక్తిః? అనభిహితే కర్మణః కా విభక్తిః? द्वितीया అభిహితమైనట్లయితే ప్రథమ. అది కర్త కర్మ సంప్రదానం వదిలేయండి. అభిహితం చేత్ ప్రథమ, అనభిహితం చేదేవ ద్వితీయ తృతీయ చతుర్థి పంచమి షష్ఠి. అంటే వాక్యములో ఒక పదము ద్వారా అది చెప్పేసి ఉన్నట్లయితే, కర్త కర్మ సంప్రదానం అపాదానం చెప్పేసి ఉన్నట్లయితే దానికి వేరే విభక్తులు రావు, ప్రథమా విభక్తి మాత్రమే చెయ్యాలి. ఎందుకంటే ఆ క్రియాపదము ముఖ్య క్రియాపదము ఆ వ్యక్తిని సూచిస్తోంది. సో అక్కడ ప్రథమా విభక్తే ప్రయోగం చేయాలి. ఓదన పచ్యతే, కిం ఓదనం, ఫలం, శాకం పచ్యతే చెప్పేశారు కాబట్టి అక్కడ ప్రథమే. పచతి కహ పాచకః, మాత సీత గీత పచతి అని చెప్పేబడింది కాబట్టి అక్కడ ప్రథమ చేసేయాలి. మిగిలిన కారకాలకి మిగతా విభక్తులు వస్తాయి. ఇది వ్యవస్థ. అదే ఇక్కడ రాయబడింది. కర్తారం బోధయితుం పునః అన్యా విభక్తి అన్యత్ర నావశ్యం, ప్రథమాం విహాయ అన్యా విభక్తి నాపేక్షతే ఇది స్వీకరణీయం. అత్ర పశ్యంతు. అతః పునః కర్తారం బోధయితుం అన్యా విభక్తి నావశ్యకి. तर्हि का विभक्तिः आवश्यकी? प्रथमा विभक्तिः. अतः सः सूत्रं न उक्तवान्. अभिहिते चेत् प्रथमा एव इति अस्ति. अतः कर्तृकरणयोः तृतीया इति सूत्रः अत्र अवसरः नास्ति. कारणं किम्? अभिहिते प्रथमा. ఇక్కడ కర్తృకరణయోः తృతీయ అనే సూత్రం రాదు. ఎందుకని? క్రియాపదము ద్వారా కర్తృపదం అభిహితమైనది కాబట్టి అభిహితే ప్రథమ. అది కర్త కావచ్చు, కర్మ కావచ్చు, కరణం కావచ్చు, ఏదైనా కావచ్చు. కర్తృకరణయోः తృతీయ इति सूत्रं कदा भवति? अनभिहिते इत्येव. तदेव लिखितमस्ति. पश्यन्तु. अत्र कर्तृकरणयोः तृतीय इति सूत्रं न भवति. तर्हि प्रथमायाः अपि सूत्रं किमपि नास्ति. क्रियापदेन उक्तम् इति कारणेन डिफाल्ट् प्रथमा विभक्ति. कर्तरि अनभिहिते एव तृतीया, करणे अनभिहिते एव तृतीया, कर्तरि अभिहिते तु प्रथमा, कर्मणि अभिहिते प्रथमा इति तात्पर्यम् अत्र स्वीकरणीयम्. एवं यदि कर्तृवाचकशब्दस्य का विभक्तिः प्रयोक्तव्या इति प्रश्नः भवति तदा उत्तरमेकमेव अस्ति. प्रथमा विभक्तिः. रामकृष्णेन ओदनः पच्यते, शिवरामेण वार्ता पठ्यते, गणेशेन चित्राणि लिख्यन्ते. अत्र तु विपरीतं. पच्यते. कः पच्यते? ओदनः. पठ्यते. का पठ्यते? वार्ता. लिख्यन्ते. कानि लिख्यन्ते? चित्राणि लिख्यन्ते. ते అనేటువంటి ప్రత్యయం ద్వారా ఓదనః వార్తా చిత్రాణి ఏతాని పదాని అభిహితాని. తర్హి తత్ర ప్రథమ कर्तृकरणयोः तृतीया इति तृतीया विभक्तिः कर्तृपदस्य इति व्यवस्था. इतः वयम् अग्रिमकक्षायां पठामः. अनन्तरं कर्मकारकं च वयं पठामः. इदानीं श्वः किं कक्षा भवतु वा? महोदय मास्तु महोदय, कृपया परीक्षा अस्ति महोदय. श्वः महोदय 3:30 परीक्षा. गणेशनिमज्जनं महोदय, कृपया महोदय. परश्वः महोदय. भवती अभिप्रायम् उक्तवती, अन्येपि वक्तव्यं खलु. भवती एव सममोदयत् तत् పెట్టండి మహోదయ, క్లాస్ పెట్టండి.
ప్రాబ్లం ఏం లేదు మహోదయ. పెట్టచ్చు మహోదయ. यतः పెట్టండి మహోదయ. इतोपि महोदय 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 सोमवासरे अहं प्रयाणे गमिष्यामि महोदय. एकं वाक्यं वदामि, एकं वाक्यं सोमवासरे भवत्याः अभिप्रायं उक्तवती, मम अपि अभिप्रायं वदामि, शृण्वन्तु सर्वे। धन्यवादः. चत्वारि म्यूट् कुर्वन्तु, हरि ओम्, सर्वेपि म्यूट् कुर्वन्तु, अन्यथा न स्वीकुर्वन्तु। एलिमेण्टरि छात्राः एव कोलाहलं कुर्वन्ति। अस्तु, भवतां पठने रुचिः अस्ति, ममापि उत्साहः अस्ति। इदानीं मम मतमस्ति 15 पुटानि पठनीयानि सन्ति, अतः श्वः द्वित्राणां यदि न शक्यते अहं रिकार्डिङ्ग् करोमि, कृत्वा स्थापयामि। अहं चिन्तयामि सोमवासरे अहं पाठ्यक्रमं समापयामि इति मम मतमस्ति वैयक्तिकम्। अतः यदि श्वः अपि भवति कक्षा, सोमवासरे पाठ्यक्रमः समापयितुं शक्यते। इदानीं वयं कुत्र स्मः? 175 खलु? एकवारं 178 महोदय. अस्माकं सिलबस् अस्ति 190, पाठ्यक्रमः अस्ति 190, 195, 196 पर्यन्तमस्ति। तत्र अन्वयक्रमः तु अभ्यासाधारितः अस्ति, अतः तत्र बहु कठिनं नास्ति। इतोपि अस्माकं समीपे प्रायः 18-19 पुटानि सन्ति पठनार्थं। श्वः एकं दिनं, परश्वः एकं दिनं च कुर्मः चेत् भवतां हस्ते 5 दिनानि भवन्ति, मङ्गल बुध गुरु शुक्र शनि। यदि अहं श्वः विरामं ददामि, पुनः मङ्गलवासरेपि मया कक्षा करणीया भवति, तस्य अपेक्षया श्वः पठामः। द्वित्राणां यदि न शक्यते अहं रिकार्डिङ्ग् कृत्वा झटिति आरोपयामि। एतावत्पर्यन्तं ह्यस्तनपाठमपि अहं रिकार्डिङ्ग् स्थापितवान्। दृष्टवन्तः वा सर्वेपि? आं महोदय। आं महोदय. अतः श्वः अपि कक्षा भवतु, परश्वः वयं पाठ्यक्रमं समापयामः, नाम कक्षायाः समापनं भवति। आवश्यकं चेत् बुधवासरे वा गुरुवासरे एकवारं समस्यासमाधानार्थम् एकवारं मिलामः इति मम मतम्। येषां न शक्यते ते द्वित्राः किञ्चित् स्वकीयकार्याणि कुर्वन्तु। रिकार्डिङ्ग् रात्रौ 8 कक्षा समाप्यते, 9 अहं रिकार्डिङ्ग् स्थापयामि। परश्वः परपरश्वः यदा अपेक्षितं तदा पठितुं शक्नुवन्ति इति मम मतम्। अस्तु, आं महोदय। धन्यवादः महोदय। पादोन-7 वयं मिलामः। यत् सन्देहादिकमस्ति श्वः एव पृच्छन्तु कृपया। एतावत्पर्यन्तं यत् जातं कारकं विषयं च पठित्वा आगच्छन्तु, एकवारं किञ्चित् वेगेन समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। आम्, इदानीं वदन्तु महोदय. मॉडल पेपर् महोदय. अच्छा, मॉडल न स्थापितं खलु? अधुना आं महोदय. स्थापयिष्यामि। आं महोदय, धन्यवादः.